वैरीनाशनं कालिकाकवचं कैलासशिखरासीनं देवदेवं जगद्गुरुं शङ्करं परिपप्रच्छ पार्वती परमेश्वरं कैलासशिखरारूढं शङ्करं वरदं शिवं देवी पप्रच्छ सर्वज्ञं सर्वदेवमहेश्वरं पार्वत्युवाच भगवन् देवदेवेश देवानां भोगदप्रभो प्रब्रूहि मे महादेव गोप्यं चेद्यदि हे प्रभो शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत् परमैश्वर्यमतुलं लभेद्येन हि तद्वत् भैरववाच वक्ष्यामि ते महादेवी सर्वधर्मविदाम्बरे अद्भुतं कवचं देव्याः सर्वकामप्रसाधकं विशेषतः शत्रुनाशं सर्वरक्षाकरं नृणां सर्वारिष्टप्रशमनं सर्वाभद्रविनाशनं सुखदं भोगदं चैव वशीकरणमुत्तमं शत्रुसङ्घाः क्षयं यान्ति भवन्ति व्याधिपीडिताः दुःखिनो ज्वरिणश्चैव स्वाभीष्टद्रोहिणस्तथा भोगमोक्षप्रदं चैव कालिकाकवचं पठेत् विनियोगः ॐ अस्य श्रीकालिकाकवचस्य भैरवऋषिः अनुष्टुप्छन्दः श्रीकालिकादेवता शत्रुसंहारार्थ जपे विनियोगः ध्यानम् ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसंघविदारिणीं नरमुण्डं तथा खण्डं कमलं च वरं तथा निर्भयां रक्तवदनां दंष्ट्रालीघोररूपिणीं साट्टहासाननां देवीं सर्वदां च दिगम्बरीं शवासनस्थितां कालीं मुण्डमालाविभूषिताम् इति ध्यात्वा महाकालीं ततस्तु कवचं पठेत्। अथ कवचः ॐ कालिका घोररूपा सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं रूपिणीं चैव ह्रां ह्रीं ह्रां रूपिणीं तथा ह्रां ह्रीं क्षौं क्षौं स्वरूपा सा सदा शत्रुन् विदारयेत्। श्रीं ह्रीं ऐं रूपिणीं देवी भवबन्धविमोचनी हुं रूपिणी महाकाली रक्षास्मां देवी सर्वदा। यया शुभो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियां। ब्राह्मी शैवी वैष्णवी च वाराही नारसिंहिका कौमार्येन्द्री च चामुण्डा खादन्तु मम विद्विषः। सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमालावृताङ्गी च सर्वतः पातु मां सदा। ह्रीं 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 कालिके घोरे दंष्ट्रेव रुधिरप्रिये रुधिरापूर्णवक्त्रे च रुधिरेणावृतस्तनी। मम शत्रुन् खादय खादय हिंस हिंस मारय मारय
भिन्दी भिन्दी च्छिन्दी च्छिन्दी उच्चाटय उच्चाटय द्रावय द्रावय शोषय शोषय स्वाहा ह्रां ह्रीं कालिकायै मदीयशत्रून् समर्पयामि स्वाहा ॐ जय जय किरिकिरि किटिकिटि कटकट मर्द मर्द मोहय मोहय हर हर मम रिपून् ध्वंस ध्वंस भक्षय भक्षय त्रोटय त्रोटय यातु धानान् चामुण्डे सर्वजनानान् राज्ञो राजपुरुषान् स्त्रियो मम वश्यान् कुरु कुरु तनु तनु धान्यं धनं मेष्वान् गजान् रत्नानि दिव्यकामिनिः पुत्रान् राजश्रियं देहि यच्छ क्षां क्षीं क्षूं क्षैं क्षौं क्षः स्वाहा फलश्रुतिः इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः वैरिणः प्रलयं यान्ति व्याधिताया भवन्ति बलहीनाः पुत्रहीनाः शत्रवस्तस्य सर्वदा सहस्रपठनात् सिद्धिः कवचस्य भवेत्तदा तत्कार्याणि च सिद्ध्यन्ति यथा शङ्करभाषितम् श्मशानाङ्गारमादाय चूर्णं कृत्वा प्रयत्नतः पादोदकेन पिष्ट्वा तल्लिखेल्लोशलाकया भूमौ शत्रून् हीनरूपा नुत्तराशिरसस्तथा हस्तं दत्त्वा तु हृदये कवचं तु स्वयं पठेत् शत्रोः प्राणप्रियष्ठां तु कुर्यान् मन्त्रेण मन्त्रवित् हन्यादस्त्रं प्रहारेण शत्रो गच्छायमक्षयम् ज्वलदङ्गारतापेन भवन्ति ज्वरिताभृशं प्रोच्छनैर्वामपादेन दरिद्रो भवति ध्रुवं वैरिनाशकरं प्रोक्तं कवचं वश्यकारकं परमैश्वर्यदं चैव पुत्रपौत्रादिवृद्धिदम् प्रभातसमये चैव पूजाकाले च यत्नतः सायंकाले तथा पाठात् सर्वसिद्धिर्भवेद्ध्रुवम् शत्रुरुच्चाटनं याति देशाद्वा विच्युतो भवेत् पश्चात् किं करतामेति सत्यं सत्यं न संशयः शत्रुनाशकरे देवी सर्वसम्पत्करे शुभे सर्वदेवस्तुते देवी कालिके त्वां नमाम्यहम् इति श्रीरुद्रयामले कालिकाकल्पे कालिकाकवचं सम्पूर्णम्।